अस्मिन् जगतीतले मनुष्यत्वं नाम मनुष्यजन्म, मुमुक्षुत्वं नाम मोक्षेच्छा, महापुरुषसंश्रयः महात्मनां दैवांशसम्भूतानाम् अनुग्रहः इतीदं पदार्थत्रयम् अत्यन्तं दुर्लभम्। इदं पदार्थत्रयं भगवतः कृपाम् अनेकजन्मकृत सुकृतपरिपाकञ्च विना दुर्लभम् इति अस्य श्लोकस्य आशयः। अथ कस्यचित् मनुष्यजन्म प्राप्तवतः अनेकजन्मकृत सुकृतवशात् मुमुक्षुत्वं सम्प्राप्तस्यापि पुरुषस्य मोक्षमार्ग उपदेष्टुः सद्गुरोः लाभः सुलभतया न स्यात्। मोक्षप्राप्त्यर्थं ब्रह्मज्ञानम् अवाप्तव्यं, ब्रह्मज्ञानावाप्त्यर्थं ब्रह्मविचारः कर्तव्यः, ब्रह्मविचारश्च गुरुमन्तरा कर्तुं नैव शक्यते। ब्रह्मविचारस्य अत्यन्तं गम्भीरत्वात्।